वां पते फल्गुने नाम सित्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति। ॐ गवां पते फल्गुनीनाम सित्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति। ॐ गवां पते फल्गुनीनाम सित्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति। ॐ गवां पते फल्गुनीनाम सित्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति। ॐ गवां पते फल्गुनीनाम सित्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति। ॐ गवां पते फल्गुनीनाम सित्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति। ॐ गवां पते फल्गुनीनाम सित्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति। ॐ गवां पते फल्गुनीनाम सित्वं तदरयमनवरुणमित्रचारु
तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां विषभोरोरवीति। ॐ गमां पतिः फल्गुनीनामसि त्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां विषभोरोरवीति। ॐ गमां पतिः फल्गुनीनामसि त्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां विषभोरोरवीति। ॐ गमां पतिः फल्गुनीनामसि त्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां विषभोरोरवीति। ॐ गमां पतिः फल्गुनीनामसि त्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां विषभोरोरवीति। ॐ गमां पतिः फल्गुनीनामसि त्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां विषभोरोरवीति। ॐ गमां पतिः फल्गुनीनामसि त्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवाजीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेतः अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां विषभोरोरवीति। ॐ गमां पतिः फल्गुनीनामसि त्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां
जीवा जीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेत अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति। ॐ गवां पतिः फल्गुनीनामसि त्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवा जीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेत अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति। ॐ गवां पतिः फल्गुनीनामसि त्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवा जीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेत अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति। ॐ गवां पतिः फल्गुनीनामसि त्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवा जीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेत अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति। ॐ गवां पतिः फल्गुनीनामसि त्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवा जीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेत अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति। ॐ गवां पतिः फल्गुनीनामसि त्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवा जीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेत अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति। ॐ गवां पतिः फल्गुनीनामसि त्वं तदरयमनवरुणमित्रचारु तं त्वा वयं सनितारं सनीनां जीवा जीवन्तमुपसंविशेम येनेमा विश्वा भुवनानि संजिता यस्य देवा अनुसंयन्ति चेत अर्यमाराजा जरस्तु विश्मान् फल्गुनीनां दिशभोरोरवीति।